बालसुब्रह्मण्यं कलवलपल्ली विराजमानपङ्कजां विभावरीं श्रुतिप्रियां वरेण्यरूपिणीं विधायिनीं विधीन्द्रसेवितां निजां च विश्वमातरं विनायिकां भयापहां सरस्वतीम् अहं भजे सनातनीं वरप्रदां सरस्वतीम् अहं भजे सनातनीं वरप्रदाम् अनेकधा विवर्णितां त्रयीसुधास्वरूपिणीं गुहान्तगां गुणेश्वरीं गुरुत्तमां गुरुप्रियां गिरेश्वरीं गुणस्तुतां निगूढबोधनावहां सरस्वतीम् अहं भजे सनातनीं वरप्रदाम् श्रुतित्रयात्मिकां सुरां विशिष्टबुद्धिदायिनीं जगत्समस्तवासिनीं जनैः सुपूजितां सदा गुहस्तुतां पराम्बिकां परोपकारकारिणीं सरस्वतीम् अहं भजे सनातनीं वरप्रदां शुभेक्षणां शिवेतरक्षयङ्करीं समेश्वरीं शुचिष्मतीं च सुस्मितां शिवङ्करीं यशोमतीं सरस्वतां सुभासमान रम्यवक्त्रमण्डलां सरस्वतीम् अहं भजे सनातनीं वरप्रदां सरस्वतीम् अहं भजे सनातनीं वरप्रदाम् सहस्रहस्तसंयुतां सुसत्यसन्धसाधितां विदां च विप्रदायिनीं समां समीप्सितप्रदां सुदर्शनां कलां महालयङ्करीं दयावतीं दयामतीं सरस्वतीम् अहं भजे सनातनीं वरप्रदां सदीश्वरीं सुखप्रदां च संशयप्रभेदिनीं जगद्विमोहनां जयां जपासुरक्तभासुरां शुभां सुमन्त्ररूपिणीं सुमङ्गलां सरस्वतीम् अहं भजे सनातनीं वरप्रदां सरस्वतीम् अहं भजे सनातनीं वरप्रदां मखेश्वरीं मुनिस्तुतां महोत्कटां मतिप्रदां त्रिविष्टपप्रदां च मुक्तिदां जनाश्रयां शिवां च सेवकप्रियां मनोमयीं महाशयां सरस्वतीम् अहं भजे सनातनीं वरप्रदां सरस्वतीम् अहं भजे सनातनीं वरप्रदाम् मुदालयां मुदाकरीं विभूतिदां विशारदां भुजङ्गभूषणां भवां सुपूजितां बुधेश्वरीं कृपाभिपूर्णमूर्तिं
ज्योतिकां सुमुक्तभूषणां परां सरस्वतीम् अहं भजे सनातनीं वरप्रदां सरस्वतीम् अहं भजे सनातनीं वरप्रदाम्.